अङ्गुष्टे स्क्रीन् पीडनम्, नोटिफिकेशन् विहारार्थे प्रभाते मोबैल् दर्शनम्। मोबैल् मे वसते 4G सर्वतं नेट्वर्कं मण्डले। द्वितीयपत्नी नमस्तुभ्यं, प्रथमपत्नी क्षमस्व मे। जियो नेट्वर्क् त्रिपुरान्तकारी, एर्टेल् ऐडिया सर्वं परारी। नेट् उचितं हुच्चु खचितं मोबैलस्य कृतं तथं। कुलदेवता वाट्सप् फेस्बुक् इष्टदेवता, इण्टर्नेट् परमात्मः। मोबैलो स्वर्गमीदृशम्। फेस्बुक्के कृतं कर्म वाट्सप्पं मे पुनराकृत। घळिघळिगे दर्शनं कुर्यात्, मनस्सन्तोषमं भूयात्। मोबैल् यूजर् नित्यमौनि, प्रतिक्षणं ब्रौसिङ्ग् कर्मणि, अप्डेट् चेक्किङ्ग् चापल्यस्य सायं प्रातः मोबैल् तीडम्। इण्टर्नेट्टस्य धर्मस्य ब्रौसिङ्गे नित्यपूजनं, नेट्टुं नश्यति मतिभ्रंशात् पृष्ठज्वलितमार्जालः। स्मार्ट्फोनाय विद्महे 4G सिंहाय धीमहे तन्नो नेट्वर्क् प्रचोदयात् इति श्रीमद् मोबैल् गीतासु उपनिषत् कलियुगद विद्यायां मोबैल् शास्त्रे श्री।